हरि ओं श्रीगुरुभ्यो नमः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। प्रियान्न सम्भवेद्दुःखमप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनाम्। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यद्यस्ति प्रतिशुश्रूषा यद्यस्ति चरितं तपः यदि चास्त्येकपत्नीत्वं सीतो भव हनूमतः निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम्। सर्वं श्रीकृष्णार्पणमस्तु। श्रीगुरुभ्यो नमः।